हरि ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 14. दिनम्। अनन्तरं 144तमः श्लोकः। यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। अत्र पदच्छेदः। यदि माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्राः रणे हन्युः तत् मे क्षेमतरं भवेत्। पुनः अत्र अप्रतीकारम् अशस्त्रं शस्त्रपाणयः तत्र अनुस्वारसन्धिः। पुनः धार्तराष्ट्रारणे तत्र विसर्गस्य लोपः। पुनः अन्युस्तत् तत्र पुनः विसर्गस्य सत्वं हन्युस्तत् इति। पुनः तन्मे इत्यत्र अनुनासिकसन्धिः भवति, तन्मे इति। पुनः अयं सन्धिः विकल्पेनैव भवति। अनन्तरं क्षेमतरं भवेत् इत्यत्र मकारस्य अनुस्वारः आदेशः। अनन्तरं पदपरिचयं पश्यामः। अत्र यदि मां वयं जानीमः। अनन्तरम् अप्रतीकारम् इत्यत्र प्रतीकारः इति शब्दः। प्रतीकारः इस् ए रियाक्षन् तथा अर्थः भवति। सो प्रतीकारः यस्य न भवति सः अप्रतीकारः, one who does not have any reaction, तथा अर्थः भवति। सो यस्य प्रतीकारः इत्युक्ते यस्य प्रतिक्रिया न भवति सः अप्रतीकारः इति, तस्य द्वितीया अप्रतीकारम्। पुनः शस्त्रम् अशस्त्रं, यः शस्त्रेण सह नास्ति सः अशस्त्रः। पुनः शस्त्रपाणयः, पुनः शस्त्राणि पाणौ येषां ते इति शस्त्रपाणयः इति बहुवचनं। पुनः धार्तराष्ट्राः, धृतराष्ट्रस्य अपत्यानि पुमांसः। पुनः रणे हन्युः तद्मे क्षेमतरं भवेत्। अत्र तरप्रत्ययः, अत्र क्षेमः भवति। अस्तु, अत्र अन्वयं पश्यामश्चेत् तत्र वस्तुतः वाक्यद्वयं भवति। एकं तु तत्र यदि धार्तराष्ट्राः शस्त्रपाणयः अशस्त्रम् अप्रतीकारं मां रणे हन्युः तदेकं वाक्यं, तद्मे क्षेमतरं भवेत् इति द्वितीयं वाक्यम्। अत्र प्रथमवाक्यस्य क्रियापदं हन्युः, विधिलिङ्गलकारः, प्रथमपुरुषबहुवचनरूपं हन्युः इति रूपं। पुनः तत्र के हन्युः, अत्र धार्तराष्ट्राः हन्युः। अत्र धार्तराष्ट्राः कीदृशाः सन्ति? शस्त्रपाणयः सन्ति, अत्र शस्त्रधारिणः सन्ति धार्तराष्ट्राः। शस्त्रं गृह्णन्तः सन्ति धार्तराष्ट्रः, ते हन्युः। अत्र कं हन्युः अथवा कान् हन्युः इत्युक्ते मां हन्युः। सो दे मे किल मी और they must kill me or they will kill me. अत्र वस्तुतः विधिलिङ्गकारस्य बहुवर्थः भवति। अतः पुनः अत्र कं हन्युः, मां हन्युः। अहं कीदृशः अस्मि? अप्रतीकारः तथा अशस्त्रः अस्मि। सशस्त्रः अप्रतीकारः अहमस्मि। तादृशं मां ते धार्तराष्ट्राः शस्त्रपाणयः हन्युः। कुत्र हन्युः? अन्युः रणे, युद्धक्षेत्रे अन्युः। शस्त्रेण नास्मि, तथैव अहं प्रतिक्रियामपि न करोमि। तथा भूतवन्तं मां धार्तराष्ट्राः शस्त्रपाणयः, शस्त्रेण ये सन्ति ते मां रणे हन्युः, ते मे किल। अत्र यदि ते माम् अन्युः तर्हि किं भवति? तत् मे क्षेमतरं भवेत्। तत् भवेत्, तत् किं भवेत्? तत् क्षेमतरं भवेत्।
that becomes the best one. अथवा श्रेयस्करं भवेत्. कस्य मम यदि ते मां मारयन्ति तद् मम क्षेमतरं भवेत् इति अत्र सम्पूर्णार्थः. अत्र सरलः एव श्लोकः अयमपि. अनन्तरम् अत्र प्रतीकारशब्दं वयं स्वीकुर्मश्चेत् तत्र वस्तुतः प्रति इत्यत्र दीर्घीकारः भवति. वस्तुतः सः दीर्घः ईकारः वैकल्पिकः, अतः प्रतिकारः इत्यपि भवितुमर्हति, प्रतीकारः इत्यपि भवितुमर्हति. अतः उभयतारूपद्वयं तत्र भवति. अत्र तु प्रतीकारः इति दीर्घत्वेन प्रयुक्तः शब्दः अयं. सः विषयः ज्ञातव्यः अत्र. अस्तु, एतावत्पर्यन्तं वयम् अर्जुनस्य वादं श्रुतवन्तः. प्रायशः 29तमश्लोकादारभ्य, तस्मात् पूर्वमेव 28तमश्लोके एव तस्य वादः आरब्धः. दृष्ट्वा इमं स्वजनं कृष्ण इत्यस्मात्. ततः 44तमश्लोकपर्यन्तं सः सर्वं वदति. ततः परं तत्र सञ्जयस्य श्लोकः कश्चन भवति. तेन तत्र प्रथमाध्यायस्य समापनं भवति. Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.